अहो भाग्यम अहो भाग्यम तु सांप्रतम राघवेश्वर स्वामी नाम दृष्टिवन्तः तु सांप्रतम वयम सर्वेपि भाग्यवन्तः अस्माकं सौभाग्यस्य दिनम् अस्ति यत् श्रीमतां चरणानां साक्षात् शंकरस्य दर्शनं जातं साक्षात् भूमौ एते शंकरावताराः सन्ति। अहं मिथिला क्षेत्रतः भवामि कर्म क्षेत्रं मम दक्षिण भारतं भवति अत्रैव अहं कर्म करोमि प्रारम्भतः मंडन मिश्रस्य भूमौ मम जन्म अस्ति भवन्तः श्रीमन्तः श्रीचरणः साक्षात् शंकराचार्य रूपेण अत्र समागताः सन्ति दर्शनेनैव वयं पुनीताः वयम् अस्तु वयमपि नितरां सन्तुष्टाः भवतो दर्शनेन। अस्तु आरम्भं करोमि सर। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य ज्योतिष वास्तु विभाग द्वारा प्रतिसप्ताहे एका विशिष्ट व्याख्यानमालायाः आयोजनम् अस्माकं विभाग मुख्यानां मार्गनिर्देशने अध्यक्षत्वे च प्रतिसप्ताहे प्रचलति। अत्र अद्य 52तमं व्याख्यानं वर्तते। तत्र अस्माकं समेषामपि सौभाग्यवशात् विशिष्टातिथिरूपेण मुख्यवक्तारूपेण च समागताः सन्ति। यथा आचार्यैः उक्तमेव गुरुकल्पाः श्री श्री राघवेश्वर भारती स्वामीजी महोदयाः एते मठाधीशाः भवन्ति श्री रामचंद्रपुर मठ इत्यस्य कर्णाटकस्थ। तेषां हार्दं स्वागतं वन्दनं च करोमि। एवमेव मुख्यातिथिरूपेण समागताः सन्ति प्रोफेसर रजनीश शुक्ल महोदयाः। एते वाइस चांसलर रूपेण कुलपति भवन्ति महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालयस्य वर्धा स्थित। एतेपि महन्तः विद्वांसाः संस्कृतशास्त्रे भवन्ति। तेषामपि हार्दं स्वागतं व्याहरामि। कार्यक्रमस्य शुभारम्भः वैदिकी मंगलाचरणेन भवति। एतदर्थं वैदिकी मंगलाचरणाय तत्र विभागस्य शोधछात्रं प्रभात पाण्डेयम् आकारयामि यत् वैदिकी मंगलाचरणं विदधातु। श्री गुरुभ्यो नमः। हरिः ओम्। वेदः सदस्य भो वेदो वेदाध्यायी सदाशिवः तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। देवदेवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक ऋषिगण वन्द्या सच्चिदानंदात्मन्य ऋग्वेद प्रिया ऋग्वेद सेवा मम धारया। श्री गुरुभ्यो नमः। हरिः ओम्। सोमानं स्वर्णं कृणुहि ब्रह्मणस्पदे कक्षीमन्तयोसिजः यो रेवान्यो अमीवः वसुवित् पुष्टिवर्धनः सनस्य सक्तुयस्तुरः मानुष्यं तन्तं ब्रह्मणस्पदे सोमिन्द्रस्य मर्त्यं दक्षिणापात्तं हसः सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यं सनिं मेधामयासिसं यस्माद्रतेन सिद्ध्यति यज्ञो विपश्चितश्चन सदेना योगमिन्वति। हरिः ओम्। धन्यवादः। इदानीम् अतिथीनां स्वागतभाषणाय अथ च कार्यक्रमस्य उद्देश्यं वक्तुम् अहम् अस्माकं विभागमुख्यान् सम्प्रार्थये प्रोफेसर राधाकान्त ठाकुर महोदयान्। स्वश्लोकं स्वपद्यं श्रावयामि। भगवत्याः मन्ये ते हि कृपाबलेन समये पुष्पञ्च वज्रायते। मन्ये ते हि कृपाबलेन समये पुष्पञ्च वज्रायते वज्रं तत्तु तृणायते कुसमये गण्यं न व्यक्तिर्बलम्। शीते चामर दोलनेन बन्धौ काष्ठं न धूमायते। शीते चामर दोलनेन बन्धौ काष्ठं न धूमायते पुच्छात् पावक योजनेन कनके लंका च भस्मायते। पुच्छात् पावक योजनेन कनके
लंका च भस्मायते। ब्रह्मांडम शकलम तवेव रचना गंधर्व देवादय। ब्रह्मांडम शकलम तवेव रचना गंधर्व देवादय। पासी त्वं कमले तथा च विलये विश्वस्य संहारणी। एका त्वं हि परात् परा भगवती भक्तस्य कान्यागति। महतः प्रमोदस्य विषयः अस्ति यत् जे इदानीं येषां दर्शनेन येषां स्मरणेन पापस्य क्षयः भवति, पुण्यस्य वृद्धिः भवति, अभिवृद्धिः भवति, तादृशः शंकरावत् साक्षात् शंकरस्य अवतारभूताः ये सन्ति पृथिव्यां, येषां दर्शने कस्य वा इच्छा नास्ति येषां दर्शनस्य, ते कृपालवः सन्ति। अत्यन्तं कृपया अस्मिन् स्वल्पेपि कार्यक्रमे ते आगताः दयालवः सन्ति। भक्तस्य कृते भगवान् साक्षात् शिवः कैलासं त्यक्त्वा पृथिव्याम् आगच्छति। साक्षात् कैलासं त्यक्त्वा शिवः यत्र भक्तः अस्ति तत्र आगच्छति। तथैव अस्माकम् उपरि एतेषां महती कृपा अस्ति यत् एते अस्माकं स्वल्पेपि कार्यक्रमे एते आगताः दयालवः, महान्तः दयालवः, दया एते आगताः। अधुनान्तरम् अस्माकं सम्पूर्ण विश्वविद्यालयस्य अद्य अभिवृद्धि, अद्य प्रभृति अस्माकं विश्वविद्यालयस्य अभिवृद्धि भविष्यति। सम्पूर्ण विश्वविद्यालयस्य परिवारस्य पक्षतः अस्माभिः श्रीमतां श्रीचरणानां तत्र अहम् अभिनन्दनं करोमि, स्वागतं करोमि। येषां दर्शनेनैव विद्यायाः उद्भवः भवति, ज्ञानस्य उद्भवः भवति, विकासः भवति, पापपङ्कस्य क्षयः भवति। वयं सर्वे पापपङ्के निमग्नाः, तेषां दर्शनेनैव उत्साहः आगच्छति, अभिवृद्धिः भवति। वारं वारं सम्पूर्ण विश्वविद्यालयस्य मङ्गलस्य दिनमस्ति। सर्वेषां पक्षतः अहं श्रीचरणानाम् अभिनन्दनं करोमि। वस्तुतः अयं कार्यक्रमः तु अस्माभिः चिन्तितं यत् ये सन्ति न पदे, ये सन्ति ज्ञानिनः सन्ति, पृथिव्यां ये ज्ञानिनः सन्ति, तेषाम् अत्र भवतु, तेषाम् आशीर्वादः अत्र अस्माकं कृते भवतु, तेषां दर्शनं भवतु करोना सङ्कटकाले। अतएव यो वा नदिष्णो विषयेतु मल्लः, यो वा नदिष्णो विषयेतु मल्लः, तन्त्रे स्वतन्त्रः निज नाम धन्यः, तन्त्रे स्वतन्त्रः निज नाम धन्यः। बुधो द्वितीयो, बुधो अद्वितीयो, he is second to none, बुधो द्वितीयो निज नाम धन्यः। कृते हि तस्य नवमालिकेयं, कृते हि तस्य यं व्याख्यानमाला तादृशानां विद्वांसां कृते इयं व्याख्यानमाला अस्माभिः आरब्धा, तत्र एते समागताः। You children, you are looking this program, you are so fortunate to see Sakshat Shiva here. You will get progressive life. So you are very fortunate to have such, to witness such program. You are very fortunate. अस्माकं सौभाग्यम् अस्ति यत् एतेषां दर्शनं जातम्। एते पुण्यवन्तः सन्ति, एते तपस्विनः सन्ति। तपस्विनां दर्शनं कुत्र भवति? गंगा साक्षात् रुदितवती, सर्वेषां पापक्षये मम का दशा भविष्यति। सर्वेषां पापक्षयं तु, पापपङ्कस्य तु निवारणम् अहं करिष्यामि। गंगा वदति मम निवारणं कः करिष्यति? तर्हि वदति यः पुण्यवान् भवति तस्य पुण्येन भवत्याः पापस्य क्षयः भवति। गंगा वदति यः पापी भवति सः आगच्छति अत्र पापस्य निवारणार्थं, पुण्यवान् तु नागच्छति, तर्हि मम पापस्य क्षयं कथं भवति? तर्हि वदति यदि पुण्यवान् दूरे अपि तिष्ठति चेत् तस्य पुण्येन भवत्याः पापस्य पापपङ्कस्य क्षयः भविष्यति। पुण्यवन्तः यन्ति सन्ति। साक्षात् शिवः कथयति, भगवती साक्षात् देवी भागवते कथयति, मद्भक्ता यत्र तिष्ठन्ति पादं प्रक्षालयन्ति च तत्स्थानं हि महत्पुण्यं तीर्थकरं भवेत्। भगवती साक्षात् भवति देवी भागवते, मम भक्ताः यत्र सन्ति तत्र तु स्थानं तीर्थकरं भवति। ते यत्र पादस्य प्रक्षालनं कुर्वन्ति तत् स्थानं ते गच्छन्ति अपि च तत् स्थानं तीर्थकरं भवति। So the place where our God is going, that place is Tirtha. So हम सर्वेषां पक्षतः अस्माकं दर्शनं एतेषां जातम्। अद्य एतेषां भाषणस्य विषयः भवति गुरुकुलं भारतं च। गुरुकुलं नाम अस्माकं शिक्षा पद्धति यत् अस्ति, पठित्वा पठित्वा महान् विद्वान् भवति। My dear children, you are becoming great scholars, but you are not becoming loyal to the family and to the country. This is the modern education. But our education starts Acharya Devo Bhava,
मातृदेवो भव, पितृदेवो भव. Our education starts from that point. This is the value of our Indian education. Gunaram is not responsible for family, he is not responsible for country. What is the use of modern education? अस्माकं गुरुकुल शिक्षा अस्ति वैयक् यः पितृभक्तः न भवति, यः मातृभक्तः न भवति, तस्य व्यक्तित्वं कीदृशं भवति? एतदेव अस्ति अस्माकं गुरुकुल शिक्षा. मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव. अस्माकं देशभक्तिः आगच्छति. अतएव एति अस्माकं श्रीचरणैः तत्र गुरुकुलं विषयम् अधिकृत्य भारतम् एतत् साक्षात् वदति मनुः, एतत् देश प्रसूतस्य सकाशादग्र जन्मना संसं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः. We scholars of this country are born to lead others. We are not here to be led by others. So you should have that personality and character to lead the world. So such education Guruji will bring in that his university. That is the theme of this lecture. Gurukulam, Gurukula Shiksha. This is not modern Shiksha. Going through so many books, you are not loyal to the country. You are not loyal to the family. That loyalty is lost. So Gurukula Shiksha means Jata भवान् देशस्य परिवारस्य भवतां यत् उत्तरदायित्वम् अस्ति तस्य रक्षणं करिष्यति. भवान् यथा अस्ति, भवान् पुरुषः अस्ति चेत् भवतां पुत्रः महापुरुषः भविष्यति. तादृशमस्ति, तादृशी अस्ति गुरुशिक्षा. एतेषां गुरोस्तु मौन व्याख्यानं, छात्रास्तु चिन्तनस्य. There is no need to speak by Guruji. By seeing him, by doing him, we are inspired to copy his personality, to follow his way. What is told by in Gita? If you are not able to know any philosophy, you copy, you follow the way by which a great person has gone, by which a great personality has traveled. अस्माभिः अधिकं न ज्ञायते चेत् एतेषां यः मार्गः अस्ति, एतेषां यत् दर्शनम् अस्ति, एतेषां यत् दैनिक्रिया अस्ति, अस्माभिः अनुग्रहणीया अस्ति, अस्माभिः अनुकरणं तस्य करणीयम् अस्ति. तेनैव अस्माकं जीवनं तत्र भवति. अन्यथा अन्धेन नियमाना यथान्धाः. अन्धेन नाम किं? यः स्वयमेव दर्शनं नास्ति, सः यदि मार्गं प्रदर्शयति चेत् कीदृशं भविष्यति अस्माकं? If you are blind and you are led by another blind, can you go to your destination? So what is our philosophy? A blind should be not led by another blind. Andhera niyamana andha. So those who are well versed in Shastra, those who have witnessed the Brahma, who has done the tapasya, who has capability to lead, we should follow them. Such is our Guruji. We should, Swamiji, great personality. If we have witnessed, I am telling very correctly, we have seen such teachers and such Guru. If he is blessing, we can go to our destination. We cannot be misled. We have seen such tantric, such a great personality. And this is another opportunity. I am seeing a great personality here. On behalf of our university, I extend warm welcome to Swamiji, to all the children who have come here to see this program. I extend warm welcome to new children and all the participants, great personalities and scholars and our teachers. सर्वेषां अहम् अभिनन्दनं करोमि. पुण्यस्य कालः अस्ति. अहं बारं एतेषां श्रीमतां चरणानां मध्ये अहं प्रणामाञ्जलिं तत्र समर्पयामि वीरवां विस्तराय. धन्यवाद महोदयः. मुख्यातिथिरूपेण तेपि समागताः सन्ति प्रोफेसर् रजनीश शुक्ल महोदयः. तेषामपि हार्दं स्वागतम्. रजनीश शुक्ल महोदयः एतत् श्रुत्वा तेपि आगताः. रजनीश शुक्ल महोदय दर्शनशास्त्रे, संस्कृतशास्त्रे किन्तु भूरि परिश्रमाः सन्ति. ते अन्ताराष्ट्रीय विश्वविद्यालयस्य कुलपतिः भवन्ति. अस्माकं स्वल्पे कार्यक्रमे एतादृश मुख्य अतिथिः आगतवन्तः. अस्माभिः चिन्तितं कदापि पुण्यं नार्जितम् अस्ति. अद्य ज्ञायते अस्माभिरपि किमपि पुण्यं कृतम् अस्ति.
अस्माभिरपि किमपि पुण्यं कुत्रापि कस्मिन्नपि जन्मनि अस्माकमपि किमपि पुण्यम् अस्ति यत् श्री स्वामिनः समागतः अस्माकं श्री चरणः समागतः तत्र उपदेष्टुं तत्रैव मुख्यातिथिरूपेण रजनीश शुक्ल महोदय यथा नाम अस्ति रजनीश मम श्लोकः अस्ति यथा मृगेन्द्रेण विना त्वरण्यं यथा मृगेन्द्रेण विना त्वरण्यं मरालवृन्देन यथा सरोवर ऋतेश शान्तं यथा च रात्रिः तथैव लोकः प्रतिभाविहीनः। अतएव चंद्रेण विना यथा रात्रि भवति रजनीश विना यथा रात्रि भवति तथैव प्रतिभा विना लोकः भवति। लोकः शोभते विद्वांसः सन्ति प्रतिभावन्तः सन्ति अतएव लोकस्य सौन्दर्यम् अस्ति सौरभम् अस्ति अन्यथा लोकस्य सौरभं न भवति। अहं रजनीश महोदयानाम् आचार्याणाम् अभिनन्दनं करोमि। ते तु अत्यन्तं इज ए ग्रेट ऑडिटर वक्ता संपूर्ण रात्रि संपूर्ण दिनं दीयते चेत् स्वल्पं भवति तादृशः भवति रजनीश शुक्ल महोदयः। रजनीश महोदयः सन्ति नाम तत्रापि शुक्ल महोदयः अपि भवन्ति। सर्वथा अत्र अस्माकं चमत्कारः आगतः अस्माकं स्वल्पे कार्यक्रमे संपूर्ण विश्वविद्यालयस्य पक्षतः तेषाम् अभिनन्दनं करोमि। तेषां चरणकमले विश्वविद्यालय पक्षतः अहं तत्र प्रणामाञ्जलिं समर्पयामि यत् रजनीश महोदयः अस्मिन् कार्यक्रमे दया समागता अस्माकं कार्यक्रमे तेषाम् अभिनन्दनं करोमि। अस्तु धन्यवादः महोदयः। क्षम्यतां पुनः स्वागतं वर्तते। इदानीं संस्कृतसप्ताहोत्सवः अपि प्रचलति। अद्यतनीयव्याख्यानस्य विषयः भवति गुरुकुलं भारतं च। अस्मिन् विषये अस्माकं मार्गदर्शनम् अस्माकं कृते बोधयिष्यन्ति गुरुकल्पाः श्री राघवेश्वर भारती स्वामी महोदयाः। अहं तान् हृदयेन विनयेन च निवेदयामि यत् अस्मान् उद्बोधयन्तु गुरुकुलं भारतं च इत्यस्मिन् विषये। स्वामीपादाः। हरे राम। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्र यमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। महान्तं सुखराशिम् अनुभवामः यत् गुरुकुलमधिकृत्य भारतमधिकृत्य तयोरविनाभावबन्धं च अधिकृत्य हृदयान्तर्गतं भावं व्याहर्तुम् अद्य शुभ अवसरः सम्प्राप्तः। तत्र च द्वारभूता इयं व्याख्यानमालिका तिरुपतिसंस्थस्य राष्ट्रीयसंस्कृतविश्वविद्यालयस्य ज्योतिषवास्तुशास्त्रविभागाभ्यां सम्भूय समायोजिता इति आदौ तयोर्विभागयोः कृते सप्रेमं नारायणस्मरणपूर्वकं विरचिताः शुभाशिषः समुल्लसन्तु। भारतस्य विद्यावैभवम् अतिशयितुं नान्येन शक्यं केनचित् राष्ट्रेण। विविधाः विद्याः कलाश्च अत्रैव राष्ट्रे साधु निबद्धाः सुष्ठु बोधिताश्च। अन्यत्र जगति यत् ज्ञानं विज्ञानं वा दृष्टचरं तदत्रैव अस्मदीयेषु 18 विद्यास्थानेषु 64 कलासु वा अन्तर्भवति गजपद इव अन्यानि पदानि। भवेयुर्वेदाः भवेदायुर्वेदः भवेयुः इतिहासपुराणानि भवेदर्थशास्त्रं राजनीतिः भवेतां नृत्यगीते शिल्पशास्त्रं वा ज्योतिषं शास्त्रं। सर्वस्यैतस्य सर्वमेतद् गुरुकुलमूलम् इति न कदापि विस्मरणीयम् अस्माभिः। आदावेव इयं प्रतिज्ञा विदन्यते अस्माभिः यत् भारतस्य भारतत्वं गुरुकुलाधीनं। भारतस्य भारतत्वं गुरुकुलाधीनं। प्रतिज्ञामेतां संसाधयितुमेव अस्माकम् अग्रिमा वाचः प्रयुज्यन्ते। राष्ट्रं नाम
न केवलं भूखण्डमात्रं वस्तुगत्या तु तत्र वसन् प्रजासमवाय एव राष्ट्रमिति कथ्यते। भारतवासित्वात् भारतीयाः इति न, परन्तु भारतीयसन्ततिः यत्र निवसति तदेव भारतम्। तथा च विष्णुपुराणम् उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्ष्यं तद् भारतं नाम भारती यत्र सन्ततिः इति। राष्ट्रस्य अभिधानं प्रजावर्गहैतुकं, वर्ष्यं तद् भारतं नाम भारती यत्र सन्ततिः। राष्ट्रस्य अभिधानं प्रजावर्गहैतुकं, न तु प्रजावर्गस्य नाम राष्ट्रमूलम् इति महदाश्चर्यस्थानमिदं निदर्शयति विष्णुपुराणम्। प्रजानां गुणशीले एव राष्ट्रस्य श्रेष्ठतां निरूपयतः। गुणशीले तु शिक्षाधीने, शिक्षा तु गुरुकुलमेव सर्वात्मनाश्रयति इति सिद्धं राष्ट्रस्य गुरुकुलमूलत्वम्। यथाभूता भवति राष्ट्रस्था विद्यापद्धतिः तथाभूतं भवति राष्ट्रम्। यथा राजा तथा प्रजाः इति तु श्रुतमेव, इदं तु श्रोतव्यं। यथा प्रजाः तथा राष्ट्रं, यथा विद्या तथा प्रजाः, यथा गुरुः तथा विद्या। यथा गुरुः तथा विद्या, यथा विद्या तथा प्रजाः, यथा प्रजाः तथा राष्ट्रम्। इत्येवं राष्ट्रस्य गुणदोषाः तत्रत्य गुरुकुलाधीनाः एव भवन्ति इति निश्चयितुं सुशकम्। समाजसंस्कारप्रबोधकं प्रकृतिप्रसादप्रचोदकं च वैदिकप्रार्थनायुगलम् अत्र स्मर्यते। आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायताम्, आस्मिन् राष्ट्रे राजन्य इषव्यशूरो महारथो जायताम्, दोग्ध्री धेनुः ओढा नड्वान् आशुसप्तिः, पुरन्धिरि योषा जिष्णु रथेष्ठा सभेयो युवा, अस्य यजमानस्य वीरो जायताम्, निकामे निकामे नः पर्जन्यो वर्षतु, फलिन्यो न ओषधयः पच्यन्ताम्, योगक्षेमो नः कल्पताम्। अपरञ्च यन्तु नदयो वर्षन्तु पर्जन्याः, सुपिप्पला ओषधयो भवन्तु, अन्नवताम् ओदनवताम् आमिक्षवताम्, एषागुं राजा भूयासम्। सर्वसमृद्धस्य सर्वाङ्गसुन्दरस्य भारतस्य परिकल्पनम् एतादृशेषु गुरुकुलगीतेषु अनेकधा दरीदृश्यते। गुरुकुलनिलयानां गुरुवरेण्यानां शिष्याणां च राष्ट्रमुद्दिश्य सन्दृष्टः सुन्दरः अयं स्वप्न एव पूर्वतनभारतस्वरूपेण सत्यसंवृत्तः। सर्वे जनाः सुखिनो भवन्तु इति तु तत एव गुरुकुलेभ्य एव प्रवृत्ता आशीर्वाणी राष्ट्रस्य परिधिम् अतिक्रम्य विश्वक्षेमं साधयति। राष्ट्रं शरीरं, विद्या तस्य आत्मा। विद्यया विहीनं राष्ट्रं शवप्रायं भवति। विद्या विभूषितं तु शिवमयं भूत्वा विराजते। विद्यया प्रजाः सुप्रजा भवन्ति, तेनैव राष्ट्रं रामराज्यपदवीम् अधिरोहति। तत्तु सर्वथा गुरुकुलाधीनमेव। विद्याकुसुमानां तु मूलं गुरुकुलवृक्षमेव भवितुमर्हति। भारतस्य भारतत्वं वेदोपनिषद्भिः, इतिहासपुराणाभ्यां, शास्त्रैः, दर्शनैः, काव्यैः, कलाभिश्च इत्यत्र नास्ति संशयलेशोऽपि। सर्वमेतत् गुरुकुलेभ्य एव यदा सम्प्रवृत्तं सम्बोधितं च तानि गुरुकुलानि विना कथंकारं वा सेत्स्यति भारतस्य भारतत्वम्। एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति मनुवाणी समग्रस्य भूमण्डलस्य गुरुत्वं भजति स्म भारतम् इति प्रथयति। तदपि पुनश्श्रेयः गुरुकुलेभ्य एव राष्ट्रस्य कृते सम्प्राप्तं भवति। सुदूरं प्रसृतः भारतीयानां गुरुकुलानां सुज्ञानगन्धः दूरदेशस्थानपि विद्यार्थीन् भारतमुद्दिश्य आह्वयमानः। यथा वृक्षस्य सम्पुष्पितस्य दूरात् गन्धो वाति इति श्रुतिं स्मारयति। पुष्पभूतानि ज्ञानसुरभीणि गुरुकुलानि तस्मिन् काले राष्ट्रवृक्षं नितरां भूषयन्ति स्म इति तु विज्ञायते। मर्यादापुरुषोत्तमं रामं विना, गीताचार्यं कृष्णं विना, वसिष्ठव्यासमुखान् मन्त्रकृतो मुनीन् विना, विष्णुगुप्तं चाणक्यं नीतिशास्त्रप्रवक्तारं विना,
शङ्कराद्यान् ब्रह्मविद्यासम्प्रदायकर्तॄन् आचार्यान् विना चन्द्रगुप्तशिवाजीप्रभृतीन् धर्मवीरान् विना भारतस्य कुतः सहजा शोभा, कुतो भारतत्वं? रामगतस्य रामत्वस्य, कृष्णगतस्य कृष्णत्वस्य, अन्येषां महापुरुषाणां च अन्तःसत्त्वस्य अभिव्यक्तिः गुरुकुलैरेव इति गुरुकुलान्येव खलु एतेषां समेषां महापुरुषरूपाणां महाशिल्पानां सुनिर्मितौ शिल्पिस्थानम् आवहन्ति। लोकगुरोः भगवतो वासुदेवस्य महर्षेः सान्दीपनेर्गुरुकुले भागवतनिरूपितो वासः। सर्वज्ञैः श्रीमदाचार्यशङ्करभगवत्पादैः गुरुकुले एव विद्यासम्प्राप्तिरिति शङ्करविजयस्य उल्लेखः। स्वीये मातृपञ्चके तैरेव प्रणीता इयं गुरुकुलप्रशंसा। पुष्णन्ति शिशुमादरात् गुरुकुलं प्रापय्य कालक्रमात् या सर्वज्ञशिखामणिं वितनुते तस्यै जनन्यै नमः। अज्ञं सर्वज्ञशिखामणिं वितनुते गुरुकुलम् इति सर्वज्ञपीठम् अधिरूढैः आद्यैः जगद्गुरुभिः अत्र स्पष्टतया उद्घुष्टम्। नन्दान्धकारं निरस्य येन विष्णुविभूतिना मौर्यसाम्राज्यरूपेण अभिनवरामराज्यं संस्थापितं सोऽपि चाणक्यः विष्णुगुप्तः तक्षशिलायाः गुरुकुले एव विद्यां प्राप। तत्रैव आचार्यपदवीम् अपि अध्यारुरोह। भारतम् इत्यत्र भाशब्दः भादीप्तौ इत्यनेन धातुना निष्पन्नः दीप्तिं ज्ञानात्मिकाम् आख्याति। तत्र ज्ञानात्मिकायां दीप्तौ सर्वथा रताः निरताः संलग्नाः भवन्ति ये त एव भारतः भवितुमर्हन्ति। न केवलं भारतवासवशादेव भारतीयाः इति व्यपदेशः, किन्तु सुज्ञानसंलग्नत्वेनैव अत्रत्यानां भारतीयपदवाच्यत्वम्। अन्यदपि अवलोकयन् तत्र स्वधीयः यदीदृशं नाम नान्यस्य राष्ट्रस्य वर्तते अस्मदीयं राष्ट्रं विहाय भारतम् इति। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयतसन्ततिः इति विष्णुपुराणोक्तिं पुनरेकवारं स्मरामः। अत्र भारतीयसन्ततिरिति गुरुशिष्यपरम्परैव अभिप्रेता अस्माकं दृष्ट्या। तथा च अभियुक्तवचनं वंशो द्विधा विद्यया जन्मना च तत्र बहु वंश्यः इति। पिता पुत्रः पौत्रः प्रपौत्रः इत्येषा जन्मना सम्पद्यमाना सन्ततिः तदपेक्षया श्रेष्ठतरः गुरुः शिष्यः प्रशिष्यः इति विद्यया सम्पद्यमाना ज्ञानसन्ततिः। इयमेव विद्यासिद्ध्या सन्ततिः भारतीयसन्ततिरिति कथ्यते। विद्या भारती इति एकमेव। सैषा ज्ञानसन्ततिः गुरुशिष्यपरम्परात्मका गुरुकुलात्मका यत्र निवसति तदेव राष्ट्रं भारतम्। राष्ट्रमेव महाप्रदीपः। तदन्तर्वर्तीनि एव गुरुकुलानि, तदग्रवर्तिनि ज्वालैव ज्ञानं। तदेतदपहाय किम् अवशिष्यते? अन्धकार एव खलु अवशिष्यते। गुरुकुलशोभिनी ज्ञानज्वालैव भारतान्तर्गतभाशब्दवाच्या। तद्विना राष्ट्रं तमोरतमेव भवति, न तु भारतम् इति किं पुनरपि वक्तव्यं भवति। गुरुकुलानाम् अभावे सर्वत्र राष्ट्रे समन्मिलिते अज्ञानान्धकारे सर्वत्र प्रसृते भारतं स्वीयं भारतत्वं विहाय भीरतमेव भवति। तमसो भीतिजनकत्वं तु प्रसिद्धमेव खलु। इदमुक्तं भवति गुरुकुलसत्त्वे भारतं, तदभावे भीरतम्, अधुनातनम् इण्डिया नामकम्। भारते सर्वत्र ज्ञानप्रसक्तिः, भीरते भयप्रसक्तिः। यथा अद्य अनुभूयते सर्वैः देशवासिभिः। यत्र भारते रामसेतोः हिमगिरेः ग्रामे ग्रामे नगरे नगरे अनन्तानि गुरुकुलानि विराजन्ते स्म। वेदघोषः शास्त्रचर्चा भारतविधानेन नृत्यगीते तत्र सर्वत्र प्रचलति स्म। तत्तु भारतम् अन्वर्थम् आसीत्। सम्प्रति तु न केवलं नाम्नो अपभ्रंशः, सञ्जातः, किन्तु देशस्यापि। गान्धिमतानुसारी कश्चन धर्मपालो नाम महनीयः स्वकीये
द ब्यूटिफुल् ट्री ग्रन्थे एवम् उल्लिखति प्राचीनभारतस्य विद्यापरिपूर्णत्वं द्वाविंशत्युत्तरे 1800तमे क्रिस्तीये वर्षे आङ्ग्लशासनादिष्टः विलियम् आडम् नाम अधिकारी भारतीयशिक्षणस्थानानि तथा तत्पद्धतिम् अनुलक्ष्य सर्वेक्षणं कृतवान्। तत्र लब्धांशाः एवं वर्तन्ते। तस्मिन् काले वङ्गदेशे तथा बिहारराज्ये 1,00,000 गुरुकुलानि आसन्। सर्वेपि जनाः सुशिक्षिताः आसन्। तस्मिन् समये मद्रास् राज्ये गुरुकुलरहितः कश्चनैको ग्रामोऽपि नासीत् इति थोमस् मन्रो एतत् पूर्वमेव उल्लिखति। तथा मुम्बै परिसरे यत्र कुत्रापि ग्रामे यदि 100 जनाः निवसन्ति तत्र निश्चयेन गुरुकुलम् एकं वर्तते। यत्र कुत्रापि ग्रामे यदि 100 जनाः निवसन्ति तत्र निश्चयेन एकं गुरुकुलं वर्तते एव इति GL प्रेण्डर्गास्ट् इत्यादयः वरिष्ठाधिकारिणः उल्लिखन्ति। अतः एकस्मिन् समये भारते सर्वत्र गुरुकुलानि अवर्तन्त इति तु सुस्पष्टं विज्ञायते। ननु यदा पूर्वोत्तरभारते गुरुकुलानि असङ्ख्यानि आसन् अधुनापि अनेकानि वर्तन्ते तत् कथं गुरुकुलं भारतञ्च इति एकवचनं प्रयुक्तम् इति शङ्का सुशका। गुरुकुलं भारतञ्च गुरुकुलमिति एकवचनं प्रयुक्तं कथं तद् एकवचनं? तत्र व्याकरणदृष्ट्या उत्तरं सुशकं। गुरुकुलमित्यत्र जाति एकवचनं। भावदृष्ट्या यद्यपि गुरुकुलानि देशतः कालतश्च भिन्नानि अनेकानि अनन्तानि आसन् सन्ति च बोधनमपि विविधानां विषयाणां तेषु प्रचलति तथापि तेषाम् उद्देश्यं सारं च एकमेव। चरमं लक्ष्यं तु समानमेव इति धिया एकवचनस्य प्रयोगः। गुरुकुलेषु भेदं वयं न पश्यामः। तर्हि कुत्र गतानि तानि असङ्ख्यानि गुरुकुलानि नाम? इदमुत्तरं तदा भारतं शासद्भिः पाश्चिमात्यैः म्लेच्छैः निष्करुणं निर्विवेकं विनाशितानि गुरुकुलानि। गुरुकुलानां विनाशस्तु भारते स्वीयं शासनं शाश्वतीकर्तुम् आङ्ग्लैरेव चिन्तितः। तदर्थं तैः विविधाश्च उपायाः प्रवर्तिताः। तेषाम् एतत् सम्यक् विदितमासीत् यत् गुरुकुलान्येव भारतस्य शक्तिमूलं। तानि विना भारतं बलवनं भवति, भारतीयाश्च निस्सत्त्वा भवन्ति। गुरुकुलानाम् अभावे सम्पादिते भारतीयान् शश्वतवशे स्थापयितुं सुशकं भवति इति सम्यक् विदितमासीत् तेषां। भारतस्य भारतत्वं गुरुकुलमूलम् इति आङ्ग्लाः सम्यक् जानन्ति स्म इति अनेन विज्ञातं भवति। अद्यापि भारतीयाः न जानन्ति एतत् इति व्यथा सञ्जायते। 1931 वर्षे इंग्लैंड देशे काचन सभा सम्पन्ना। तत्र च गान्धी महोदयेन ब्रिटिश प्रशासनम् अधिक्षिप्तं। तेन एवमुक्तं यतो भवद्भिः भारतीय विद्यानां युगपुराणः पुरातनः कल्पवृक्षः बुद्धिपूर्वं सञ्छिन्नः, तस्मादेव वर्षशतात् पूर्वं विद्यावतां यत् परिमाणमासीत् तदपेक्षया महती न्यूनता अधुना दरीदृश्यते। गान्धिमहोदयेनापि एतद् दृष्टं। तन्मतानुसारेण धर्मपालमहोदयेन द ब्यूटिफुल् ट्री इति ग्रन्थे सविस्तरं प्रतिपादितम् इदं। किमिति? गुरुकुलविनाशस्य कृते आङ्ग्लैः यदि चिन्तितं, ये प्रयत्नाः कृताः, वर्णविरोधसृष्टिः, भारतीयेषु समभावेन जीवत्सु जातिभेदद्वारा यथा नित्यं तयोर्मध्ये मत्सरः कलहश्च स्यात् तथा शासनं कृतं, तदपि यदा निष्फलं सञ्जातं तदा निम्नवर्णानां वनवासिनां च आङ्ग्लशिक्षणं दत्त्वा तेषां मनसि उच्चवर्णिकान् प्रति विद्वेषोत्पादनार्थं प्रयत्नः कृतः। सर्वस्य गुरुकुलविनाशप्रक्रमस्य
यः कारणपुरुषः तं मेकाले नामानं श्वेतयवनं भारतभाग्यभङ्गकारिणं के वा न जानन्ति भारतीयाः। तस्यैव उद्घोषद्वयं सर्वं स्पष्टयति किं सञ्जातं तत्समये। प्रथमः उद्घोषः इंग्लैंड देशस्य महासंसदि तेन मेकाले नामकेन श्वेतयवनेन प्रथमम् एवम् उद्घोषितम् आसीत् यत् समग्रं भारतं मया पूर्णतया अवलोकितं। तत्र भारते न क्वापि एकोपि भिक्षुकः चोरः मया दृष्टचरोऽभूत्। अहो सम्पत्समृद्धिः अस्मिन् राष्ट्रे, अहो प्रजानां भावोन्नतिः शीलोन्नतिश्च, अहो महती शक्तिः एतान् विजेतुं वशे स्थापयितुं न कदापि शक्यं चिन्तयेऽहं यदि सर्वस्यैतस्य मूलभूता अद्रत्या सनातनी संस्कृतिः आध्यात्मिकी परम्परा च न विनाश्यते। तदर्थं मम मन्त्रणं भारतीया विद्यापद्धतिः प्रथमं विनाशयितव्या, तत्स्थाने अस्मदीया आङ्ग्लशिक्षापद्धतिः प्रतिष्ठापयितव्या। यतो सनातनी विद्यापद्धतिरेव संस्कृतेः परम्परायाश्च मूलघाते वृक्षस्य नाशः सुनिश्चितः। धवलयवनाः भुवनश्रेष्ठाः, तेषां भाषा भूषा भोजनं जीवनविधानं च अस्मदपेक्षया श्रेष्ठतरं। तत्प्रणीता विद्यापद्धतिः सर्वोत्तमा, भारतीयं तु सर्वं निकृष्टम् इत्येष भावः यथा भारतीयेषु प्ररूढः प्रसृतश्च स्यात् तथा यथाशक्ति प्रयतितव्यम्। तदा भारतीयाः आत्मसमादरं स्वीयां संस्कृतिं च परित्यजेयुः। तथा सति अस्मत् संकल्पसिद्धिः हस्तापन्ना भवति, भारतं च चिराय अस्मद्वशे भवति इति तस्य पूर्वोद्घोषः। तस्य उत्तरोद्घोषः सार्धसंवत्सरे गते, प्रथमोद्घोषसमनन्तरं सार्धसंवत्सरे गते स एव स्वीयं पितरमुद्दिश्य विलिखिते स्वकीये पत्रे एवं वक्ति। सार्धसंवत्सरसमनन्तरम् अत्र भारते अधुना अस्माकम् आङ्ग्लशालाः महता वेगेन वर्धमाना वर्तन्ते। महतीं संख्यां शिक्षार्थिनां पश्यामि, येन तेषां सर्वेषां शिक्षाप्रदानं कष्टाय भवति। इदानीम् अस्य शिक्षाविधानस्य हिन्दूनामुपरि सनातनपथानुयायिनामुपरि महान्तं परिणामम् अनुपश्यामि। यैर्नाम हिन्दुभिः आङ्ग्लशिक्षणं प्राप्तं न कदापि ते यथार्थं स्वधर्मनिष्ठा भवन्ति। हिन्दवः ये आङ्ग्लशिक्षणं प्राप्तवन्तः ते न कदापि स्वधर्मनिष्ठा भवन्ति। यदि ईदृशमेव शिक्षाविधानम् अग्रेपि अनुस्रियते 30 वर्षसमनन्तरं, केवलं 30 वर्षसमनन्तरम् उच्चवार्णिकेषु न कोऽपि विग्रहाराधकः सम्पूर्णे भारतीय लभ्येत इति सुदृढो विश्वासः मयि वर्तते। न केवलं तावदेव सन्तोष्टव्यम् अस्माभिः, मत्प्रणीतैव शिक्षापद्धतिः यदि अनुवर्तते अत्र भारते हिन्दूनां क्రైస్తत्वे परिवर्तनस्य न कोऽपि प्रयासः आवश्यकः। अस्माभिः प्रदीयमानं शिक्षणमेव तत् कार्यं कर्तुं बलं। किं कार्यं? हिन्दूनां क्రైస్తत्वे परिवर्तनकार्यं कर्तुं शिक्षणमेव अलं, न कोऽपि अन्यः प्रयासः आवश्यकः इति उद्घोषद्वयं तस्यैव। मेकाले कृतः प्रथमोद्घोषः प्रसिद्धः एव, परं द्वितीयोद्घोषं बहवो न जानन्ति। यत्र मेकाले शिक्षायाः फलश्रुतिः प्रत्यक्षा भवति। किं सञ्जातं? मेकाले शिक्षणप्रवर्तनात् समनन्तरं भारते किं सञ्जातम् इति तस्यैव पत्रं स्पष्टयति। अत्र नाशः तत्र सृष्टिः। पूर्वम् इंग्लैंड देशे धनिनामेव शिक्षणलाभः आसीत्, आढ्यानामेव शिक्षणलाभः आसीत्, न तु सर्वेषां जनानां कृते। शिक्षणं सार्वजनीनं नासीत् तत्र इति। किं भवति? मद्रासे प्रदेशे स्थितः कश्चन बेल् नामकः क्रिस्तीयः आचार्यः भारतेऽस्मिन् विद्यमानं सार्वजनीनं शिक्षणक्रमं दृष्ट्वा प्रमुदितः सन् तं
शिक्षणविधानम् इङ्ग्लेण्ड् देशं प्रति निनाय इङ्ग्लेण्ड् देशे यदद्य सार्वजनीनं शिक्षणविधानं प्रवर्तते तद् भारतमूलमेव इत एव नीतम् इति अस्मद्राष्ट्रं तेषाम् अद्यापि गुरुस्थानं भजति सार्वजनीनं शिक्षणम् इत एव गतं तत्र इङ्ग्लेण्ड् देशमध्ये ततः पूर्वं केवलं धनिनामेव शिक्षणं न तु सार्वजनीनं शिक्षणम् अस्मद्राष्ट्रे सम्भूतां गुरुकुलानां हानिम् अधिकृत्य केवलं चिन्तया विलापैर्वा न किञ्चिदस्ति प्रयोजनं गतं तु गतमेव हि किमधुना कर्तव्यमस्ति इति चिन्तनीयं तद्दिश कार्यं करणीयं कार्यहीनैः व्यर्थवचोभिः किं वा प्रयोजनं यद्हृदये तद्वचने यद्वचने तत्कर्मणि सत्पुरुषेण एवमेव भाव्यं खलु अनेनैव भावेन अनेके देशभक्ताः धर्मयोद्धाः कालोचिते कार्ये नितरां निमग्नाः वर्तन्ते तेषां मध्ये अस्माकमपि गुरुकुलपरम्परायाः पुनरुज्जीवनार्थं किञ्चित् कार्यं प्रचलति दक्षिणवाराणसी इति प्रसिद्धे पश्चिमसमुद्रतीरे विनिविष्टे कर्नाटकराज्यान्तर्गते गोकर्णनामके महाक्षेत्रे आचार्यवर्यस्य विष्णुगुप्तस्य शुभाभिधानेन विश्वविद्यापीठमेकं सम्प्रति संस्थाप्यमानं मध्येन्धकारं महादीपमिव विराजते तादृशेषु संस्थानेषु जगति प्रथमभूतस्य अधुना सर्वनाशं प्राप्तस्य तक्षशिलायाः विश्वविद्यालयस्य पुनरवतरणमेव इदं विष्णुगुप्तविश्वविद्यापीठम् ऋषियुगनवयुगयोः सम्मेलनम् अस्मिन् स्थाने सञ्जातम् तत्र 18 विद्यास्थानानि 64 कलाश्च अधुनातनविद्यापद्धत्या साकं बोध्यन्ते विद्वद्विद्याः वीरविद्याश्च अत्र साहचर्यं भजन्ते गुरुकुलवासस्य सुफलं सम्पूर्णतया सम्प्राप्य जीविकानिर्वाहाय आधुनिकानामपि विषयाणाम् अधीतिः इह सुशका यहैव अक्षराभ्यासं समारभ्य विद्याभ्यासं यहैव समारभ्य विद्याकाङ्क्षी यहैव महामहोपाध्यायो भूत्वा निष्क्रान्तो भवेत् सनातनविनूतनविद्ययोः उभयोरपि पारङ्गतो भवेत् इति सञ्चिन्त्य संस्थापितम् एतत् विद्यास्थानं वेदाः उपवेदाः वेदाङ्गानि शास्त्राणि दर्शनानि कलाः एतासां सर्वासां भारतीयानां विद्यानां परिचयः प्रवेशश्च प्राप्तव्यः एकस्मिन् द्वयोः त्रिषु चतुर्षु वा विद्यासु यथाशक्ति छात्रः पारङ्गतो भवेत् इति परिकल्पना परश्शतम् आचार्याः परसहस्रं विद्यार्थिनश्च विश्वविद्यापीठस्य छत्रछायायां विकसत्सु सप्ताधिकेषु गुरुकुलेषु श्रीभारत्याः सुप्रसादस्य सङ्ग्रहणे वितरणे च सम्प्रति संलग्नाः न ह्येकः प्रदीप्तः पर्याप्तः समस्ते राष्ट्रे विततं प्रगाढं तमः दूरीकर्तुं ग्रामे ग्रामे नगरे नगरे दिशि दिशि देशे देशे एतादृशानां भारतीयविद्यावितरणस्थानानाम् आविर्भावो भूयात् येन भारतस्य भारतत्वं पुनरुज्जीवितं भवेत् भारतस्य चित्प्रभया व्याप्तं भूमण्डलं भारतमेव भवेत् इत्याशास्मि हरे राम।